अथ सप्तचत्वारिंशोऽध्यायः 47th chapter. उवाच वीक्ष्य कृष्णानुचरं व्रजस्त्रियः प्रलम्ब बाहुं नवकञ्जलोचनम् पीताम्बरं पुष्करमालिनम् लसन्मुखारविन्दं मणिमृष्टकुण्डलम् श्रीशुकौवाच तं वीक्ष्य कृष्णानुचरं व्रजस्त्रियः प्रलम्बबाहुं नवकञ्जलोचनं पीताम्बरं पुष्करमालिनम् लसन्मुखारविन्दं मणिमृष्टकुण्डलम् स्मिता कोऽयमपीच्य दर्शनः शुचिस्मिता कोऽयमपीच्य दर्शनः शुचिस्मिता कोऽयमपीच्य दर्शनः कस्याच्युतवेशभूषणः कुतश्च कस्याच्युतवेशभूषणः कुतश्च कस्याच्युतवेशभूषणः सर्वा परिवव्रुरुत्सुकाः इति स्म सर्वा परिवव्रुरुत्सुकाः इति स्म सर्वा परिवव्रुरुत्सुकाः तमुत्तमश्लोकपदाम्बुजाश्रयम् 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 शुचिस्मिता कोऽयमपीक्ष्य दर्शनः कुतश्च कस्याच्युतवेशभूषणः इति स्म सर्वा परिवव्रुरुत्सुकाः तमुत्तमश्लोकपदाम्बुजाश्रयम् प्रश्रयेण अवनतासु सत्कृतम् सम्प्रश्रयेण अवनतासु सत्कृतम् सम्प्रश्रयेण अवनतासु सत्कृतम् हासे क्षणसुनृतादिभिः सम्प्रीडासेक्षणसूनृतादिभिः सम्प्रीडासेक्षणसूनृतादिभिः मोहित्य पृच्छन् उपविष्टमासने रहस्य पृच्छन्नुपविष्टमासने रहस्य पृच्छन्नुपविष्टमासने ध्याय सन्देशहरं रमापतेः विज्ञाय सन्देशहरं रमापतेः विज्ञाय सन्देशहरं रमापतेः तं प्रश्रयेण अवनतासु सत्कृतं सम्प्रीडासेक्षणसूनृतादिभिः रहस्य पृच्छन्नुपविष्टमासने विज्ञाय सन्देशहरं रमापतेः स्वामिमस्त्वां यदुपतेः पार्षदं समुपागतम् जामीमस्त्वां यदुपतेः पार्षदं समुपागतम् जामीमस्त्वां यदुपतेः पार्षदं समुपागतम् भद्रेह प्रेषितः पित्रोर्भवान् प्रियचिकीर्षया तत्रेह प्रेषितः पित्रो भवान् प्रियचिकीर्षया भद्रेह प्रेषितः पित्रो भवान् प्रियचिकीर्षया जानीमस्त्वां यदुपतेः पार्षदं समुपागतम् भद्रेह प्रेषितः पित्रो भवान् प्रियचिकीर्षया
व्रजे तस्य स्मरणीयं न चक्ष्महे अन्यथा वो व्रजेतस्य स्मरणीयं न चक्ष्महे अन्यथा वो व्रजेतस्य स्मरणीयं न चक्ष्महे अनुबन्धो बन्धूनां मुनेरपि तु दुस्त्यजः स्नेहानुबन्धो बन्धूनां मुनेरपि सुदुस्त्यजः स्नेहानुबन्धो बन्धूनां मुनेरपि सुदुस्त्यजः अन्यथा वो व्रजेतस्य स्मरणीयं न चक्ष्महे स्नेहानुबन्धो बन्धूनां मुनेरपि सुदुस्त्यजः अन्येषु अर्थकृता मैत्रीया पदर्थविडम्बनम् अन्येषु अर्थकृता मैत्रीया पदर्थविडम्बनम् अन्येषु अर्थकृता मैत्रीया पदर्थविडम्बनम् स्त्रीषु कृता यद्वत् सुमनस्सु इव षट्पदैः स्त्रीषु कृता यद्वत् सुमनस्विव षट्पदैः स्त्रीषु कृता यद्वत् सुमनस्विव षट्पदैः अन्येषु अर्थकृता मैत्रीया पदर्थविडम्बनम् स्त्रीषु कृता यद्वत् सुमनस्विव षट्पदैः त्वं त्यजन्ति गणिका अकल्पं नृपतिं प्रजाः यजन्ति गणिका अकल्पं नृपतिं प्रजाः निःसंत्यजन्ति गणिका अकल्पं नृपतिं प्रजाः विद्या आचार्यं ऋत्विजो दत्तदक्षिणम् अधीतविद्या आचार्यं ऋत्विजो दत्तदक्षिणाम् अधीतविद्या आचार्यं ऋत्विजो दत्तदक्षिणाम् निःसंत्यजन्ति गणिका अकल्पं नृपतिं प्रजाः अधीतविद्या आचार्यं ऋत्विजो दत्तदक्षिणम् फलं वृक्षं भुक्त्वा च अतिथयो तदानीतफलं वृक्षं भुक्त्वा च अतिथयो गृहम् तदानीतफलं वृक्षं भुक्त्वा च अतिथयो गृहम् मृगास्तथारण्यं जारो भुक्त्वा रतां स्त्रियम् मृगास्तथारण्यं जारो भुक्त्वा रतां स्त्रियम् दग्धं मृगास्तथारण्यं जारो भुक्त्वा रतां स्त्रियम् तथापीतफलं वृक्षं भुक्त्वा च अतिथयो गृहम् दग्धं मृगास्तथारण्यं जारो भुक्त्वा रतां स्त्रियम् गोप्यो हि गोविन्दे गतवाकाय मानसाः गोप्यो हि गोविन्दे गतवाकाय मानसाः गोप्यो हि गोविन्दे गतवाकाय मानसाः भूते व्रजं याति उद्धवे त्यक्तलौकिकाः कृष्णदूते व्रजं याते उद्धवे त्यक्तलौकिकाः कृष्णदूते व्रजं याते उद्धवे त्यक्तलौकिकाः इति गोप्यो हि गोविन्दे गतवाकाय मानसाः कृष्णदूते व्रजं याते उद्धवे त्यक्तलौकिकाः ध्यायन्त्यः प्रियकर्माणि रुदन्त्यश्च गतप्रियः गायन्त्यः प्रियकर्माणि रुदन्त्यश्च गतप्रियः गायन्त्यः प्रियकर्माणि रुदन्त्यश्च गतप्रियः संस्मृत्य संस्मृत्य यानि कैशोरबाल्ययोः तस्य संस्मृत्य संस्मृत्य यानि कैशोरबाल्ययोः तस्य संस्मृत्य संस्मृत्य यानि कैशोरबाल्ययोः गायन्त्यः प्रियकर्माणि रुदन्त्यश्च गतप्रियः तस्य संस्मृत्य संस्मृत्य यानि कैशोरबाल्ययोः किं मधुकरं दृष्ट्वा ध्यायति कृष्णसङ्गमम् काचिन्मधुकरं दृष्ट्वा ध्यायन्ति कृष्णसङ्गमम् काचिन्मधुकरं दृष्ट्वा ध्यायन्ति कृष्णसङ्गमम् रक्षा
प्रस्तावितं दूतं कल्पयित्वेदमब्रवीत् प्रियप्रस्तावितं दूतं कल्पयित्वेदमब्रवीत् प्रियप्रस्तावितं दूतं कल्पयित्वेदमब्रवीत् काचिन्मधुकरं दृष्ट्वा ध्यायन्ते कृष्णसङ्गमम् प्रियप्रस्तावितं दूतं कल्पयित्वेदमब्रवीत् उवाच गोप्युवाच मधुपति तव बन्धो मा स्पृशाङ्घ्रिं सपत्न्याः मधुमहितवबन्धो मास्पृशान्वितपत्न्याः मधुमहितवबन्धो मास्पृशान्वितपत्न्याः मा स्पृशाङ्घ्रिं सपत्न्याः मास्पृशान्घ्रिं सपत्न्याः मास्पृशान्घ्रिं सपत्न्याः विलुलितमाला कुङ्कुमश्मश्रुभिर्नः कुचविलुलितमाला कुङ्कुमश्मश्रुभिर्नः कुचविलुलितमाला कुङ्कुमश्मश्रुभिर्नः मधुपतिस्तन्मानिनीनां प्रसादम् वहतुमधिपतिस्तन्मानिनीनां प्रसादम् वहतुमधिपतिस्तन्मानिनीनां प्रसादम् यदि विडम्बितं यस्य दूतस्त्वमीदृक् सहसि विडम्ब्यं यस्य दूतस्त्वमीदृक् येषु सहसि विडम्ब्यं यस्य दूतस्त्वमीदृक् उवाच मधुमहितवबन्धो मास्पृशान्घ्रिं सपत्न्याः कुचविलुलितमाला कुङ्कुमश्मश्रुभिर्नः वहतुमधिपतिस्तन्मानिनीनां प्रसादम् यदु सदसि विडम्ब्यं यस्य दूतस्त्वमीदृक् रसुदां स्वामोहिनीं पाययित्वा सकलधरसुधां स्वां मोहिनीं पाययित्वा सकलधरसुधां स्वां मोहिनीं पाययित्वा इव सद्यः तत्यजेस्मान् भवादृक् सुमनसैव सद्यः तत्यजेस्मान् भवादृक् सुमनसैव सद्यः तत्यजेस्मान् भवादृक् कथं तत्पादपद्मं पद्मा परिचरति कथं तत्पादपद्मं तु पद्मा परिचरति कथं तत्पादपद्मं तु पद्मा हृतचेता उत्तमश्लोकजल्पैः उत्तमश्लोकजल्पैः यदि बदहृतचेता उत्तमश्लोकजल्पैः धरसुधां स्वां मोहिनीं पाययित्वा सुमनसैव सद्यः तद्यजेस्मान् भवादृक् परिचरति कथं तत्पादपद्मं तु पद्मा यदि बदहृतचेता उत्तमश्लोकजल्पैः बहुषडङ्ग्रे गायसि त्वं यदूना बहुषडङ्ग्रे गायसि त्वं यदूना बहुषडङ्ग्रे गायसि त्वं यदूनाम् गृहाणामग्रतो नः पुराणम् अधिपतिमग्रहाणामग्रतो नः पुराणम् अधिपतिमग्रहाणामग्रतो नः पुराणम् विजय सखसखीनां गीयतां तत्प्रसङ्गः सखसखीनां गीयतां तत्प्रसङ्गः विजय सखसखीनां गीयतां तत्प्रसङ्गः कुचरुजस्ते कल्पयन्तीष्टमिष्टाः कुचरुजस्ते कल्पयन्तीष्टमिष्टाः क्षपितकुचरुजस्ते कल्पयन्तीष्टमिष्टाः किमिह बहुषडङ्घ्रे गायसि त्वं यदूनाम् अधिपतिमगृहाणामग्रतो नः पुराणम् विजय सखसखीनां गीयतां तत्प्रसङ्गः क्षपितकुचरुजस्ते कल्पयन्तीष्टमिष्टाः
चरसायां का स्त्रियस्तद्धुरापाः भूमिचरसायां का स्त्रियस्तद्धुरापाः भूमिचरसायां का स्त्रियस्तद्धुरापाः चिरः सद्ब्रूविजृम्भत्यया स्युः कपटरुचिरः सद्ब्रूविजृम्भस्य स्युः कपटरुचिरः सद्ब्रूविजृम्भस्य स्युः रज उपास्ते यस्य भूतिर्वयं का रज उपास्ते यस्य भूतिर्वयं का रज उपास्ते यस्य भूतिर्वयं का कृपणपक्ष्ये युक्तमश्लोकशब्दः कृपणपक्षे उत्तमश्लोकशब्दः अपि च कृपणपक्षे उत्तमश्लोकशब्दः भूमिचरसायां का स्त्रियस्तद्धुरापाः कपटरुचिरः सद्ब्रूविजृम्भस्य स्युः चरणरज उपास्ते यस्य भूतिर्वयं का अपि च कृपणपक्षे उत्तमश्लोकशब्दः शिरसि पादं वेद्यहं चाटुकारैः शिरसि पादं वेद्यहं चाटुकारैः शिरसि पादं वेद्यहं चाटुकारैः मनुनं विदुषस्ते भेत्य दौत्यैर्मुकुन्दात् मुकुन्दाद अनुनय विदुषस्ते दौत्यैर्मुकुन्दाद इह विमृष्टा पत्यपत्यन्यलोका सर्वैः विसृष्टा पत्यपत्यन्यलोका सर्वैः विसृष्टा पत्यपत्यन्यलोका कृतचेता किं नु सन्धेयमस्मिन् यस्यचेता किं नु सन्धेयमस्मिन् यस्यचेता किं नु सन्धेयमस्मिन् यस्यशिरसि पादं वेद्यहं चाटुकारैः अनुनय विदुषस्ते भेद्यदौत्यैर्मुकुन्दात् सुहृदैः विसृष्टा पत्यपत्यन्यलोका सन्धेयमस्मिन् इव कपीन्द्रं विव्यधेनुद्धधर्मा इव कपीन्द्रं विव्यधेनुद्धधर्मा कपीन्द्रं विव्यधेनुद्धधर्मा कृतविरूपां श्रीचितकामयाना श्रियमकृतविरूपां श्रीचितकामयानां श्रियमकृतविरूपां श्रीचितकामयानां मनुमपि बलिमत्वा वेष्टयद्वाङ्क्षवद्यः बलिमपि बलिमत्वा वेष्टयद्वाङ्क्षवद्यः बलिमपि बलिमत्वा वेष्टयद्वाङ्क्षवद्यः सितसख्यैः दुस्त्यजस्तत्कथार्थः सदरमसितसङ्ख्येस्तत्कथार्थः सदरमसितसङ्ख्येस्तत्कथार्थः मृगयोरिव कपीन्द्रं विव्यधेनुद्धधर्मा श्रियमकृतविरूपां श्रीचितकामयानां बलिमपि बलिमत्वा वेष्टयद्वाक्षवद्यः कथार्थः चरितलीला कन्नपीयूष विप्रुट चरितलीला कर्णपीयूष विप्रुट चरितलीला कर्णपीयूष विप्रुट विदूतद्वन्द्वधर्मा विनष्टाः सदनविदूतद्वन्द्वधर्मा विनष्टाः सदनविदूतद्वन्द्वधर्मा विनष्टाः सपतिगृहकुटुम्बं दीनमुत्सृज्य दीना सपतिगृहकुटुम्बं दीनमुत्सृज्य दीना सपतिगृहकुटुम्बं दीनमुत्सृज्य दीना
इह विहङ्गा भिक्षुचर्यां चरन्ति मयमृतमिव जिह्मव्याहृतं श्रद्धदानाः अमृतमिव ज्ञा कृष्णवद्धो हरिण्यः रसकृते दत्तन्नख स्पर्शति व्रस्वररुज उपमन्त्रिन् धन्यताम् अन्यवार्ता व्याहृतं श्रद्धदानाः पुलिगरुतमिव ज्ञा कृष्णवद्धो हरिण्यः जलचरकृते तन्नख स्पर्शति व्रस्वररुज उपमन्त्रिन् धन्यतामन्यवार्ता पुनरागं प्रेयसा प्रेषितः किम् प्रियसखा पुनरागा प्रेयसा प्रेषितः किम् प्रियसखा पुनरागा प्रेयसा प्रेषितः किम् मुनन्दे माननीयोऽसि मेघ परयति मनुन्दे माननीयोऽसि मेघ परयति मनुन्दे माननीयोऽसि मेघ कथमिहास्मान् दुस्त्यजद्वन्द्वपार्श्वम् नयसि कथमिहास्मान् दुस्त्यजद्वन्द्वपार्श्वम् नयसि कथमिहास्मान् दुस्त्यजद्वन्द्वपार्श्वम् पुरसि सौम्य श्रीवधू साकमास्ते सततमुरति सौम्य श्रीवधू साकमास्ते सततमुरति सौम्य श्रीवधू साकमास्ते मधु पुण्यां पार्यपुत्रोऽधुनास्ते मधुपर्या मार्यपुत्रोऽधुनास्ते मधुपर्या मार्यपुत्रोऽधुनास्ते पितृगेहा सौम्य बन्धूंश्च स्मरति शत्रुगेहान् सौम्यबन्धूंश्च गोपान् स्मरति शत्रुगेहान् सौम्यबन्धूंश्च गोपान् कथानः किङ्करीणां वृणीते क्वचिदपि किङ्करीणां वृणीते क्वचिदपि किङ्करीणां वृणीते गुरुसुगन्धं मूर्ध्यधास्यत् कदा नो भुजमगुरुसुगन्धं मूर्ध्यदास्यत् कदा नो भुजमगुरुसुगन्धं मूर्ध्यदास्यत् कदा नो अधिपतमधुपर्या मार्यपुत्रोऽधुनास्ते स्मरति शत्रुगेहान् सौम्यबन्धूंश्च गोपान् क्वचिदपि सकथानः किङ्करीणां वृणीते भुजमगुरुसुगन्धं मूर्ध्यदास्यत् कदा नो उवाच श्रीशुक उवाच श्रीशुक उवाच भवो निशम्यैवं कृष्णदर्शनलालसाः अथोद्धवोऽनिशम्येवं कृष्णदर्शनलालसाः अथोद्धवोऽनिशम्येवं कृष्णदर्शनलालसाः प्रियसन्देशैः गोपीर् इदम् अभाषत
सान्त्वयन् प्रियसन्देवीर्गोपीरिदम् अभाषत सान्त्वयन् प्रियसन्देवीर्गोपीरिदम् अभाषत श्रीशुकौवाच मधोद्धवोऽनिरम्येवं कृष्णदर्शनलालसाः सान्त्वयन् प्रियसन्देवीर्गोपीरिदम् अभाषत श्रीहरये नमः हरये नमः श्री हरये नमः श्री हरये